व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीश। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। साम्प्रतं प्रथमाध्यायस्य चतुर्थपादस्य द्वितीयं सूत्रं विप्रतिषेधे परं कार्यम् एतस्य व्याख्यानं प्रचलति। अद्य विचारः वर्तते, यतो हि सः विचारः साम्प्रतमेव चलत्येव, यत् एतस्य विप्रतिषेधे परं कार्यमिति सूत्रस्य किं प्रयोजनम्। यथा पूर्वम् उक्तमासीत् यत् एतस्य सूत्रस्य बहूनि प्रयोजनानि अत्र भगवता भाष्यकारेण भगवता कात्यायनेन च प्रदर्शितानि। अधुनापि तावत् भगवतः कात्यायनस्य वार्तिकमस्ति, आत्मनपुंसकोपसर्जनह्रस्वत्वानि अयवायवावेकादेशतुग्विधिभ्यः। किं तात्पर्यं भवति? अर्थात् आत्वं नपुंसकोपसर्जन ह्रस्वम् इत्यादि सर्वाणि प्रवाद्य अय आदेशः, अव आदेशः, आय आदेशः, आव आदेशः एवमेव एकादेशः तुग् विधयः भवन्ति। किञ्चैतत् स्वरूपं वर्तते, किञ्च उदाहरणम् इत्तावदुच्यते। आत्मनपुंसकोपसर्जन ह्रस्वत्वानि अयवायवेकादेश तुग्विधिभ्यो भवति अन्तरङ्गतः। अत्र आत्मं नपुंसकह्रस्वत्वम् उपसर्जनह्रस्वत्वं च प्रवाद्य अन्तरङ्गतः तत्र भवति कार्यम्। अत्र उच्यते कीदृशं स्वरूपं वर्तते, किञ्च तेषाम् अत्र प्राप्ति भवति, किञ्च भवितव्यम् इति तावत् अत्र विचारः भवति। यथा वेञ तन्तुसन्ताने धातु शो तनुकरणे ग्लै हर्षक्षये म्लै म्लाने इति धातवः सन्ति। एते सर्वेपि धातवः एजन्तः सन्ति। फलतः अत्र आत्मस्यापि प्राप्तिः भवति, अन्यस्य कार्यस्य चापि प्राप्तिर्भवति। तत्र अत्र आदेश उपदेशे शिति इति सूत्रेण आत्मस्य प्राप्तिर्भवति। अत्र वे सन्ताने इति धातु वर्तते, अत्र अनियर् प्रत्ययः भवति। एवं शो तनुकरण इत्यस्मादपि तत्र अनियर् प्रत्ययः, ग्लै इत्यस्मादपि अनियर् प्रत्ययः, म्लै इत्यस्यापि अनियर् प्रत्ययः अत्र भवति। एवम् अत्र ग्लै इत्यस्मात् अत्र छत्रम् इति वर्तते। तत्र ग्लायति इति ग्लाः, म्लायति इति म्लाः, ग्लः क्षत्रम् इति ग्लाक्षत्रम्, म्लः क्षत्रम् इति म्लाक्षत्रम् एव रुद्रस्वरूपम् अत्र वर्तते। किञ्चैतत् स्यात्, किञ्च अत्र करणीयं वा, अत्र विधयः वर्तन्ते। अत्र वे शो ग्लै म्लै एतेभ्यः धातुभ्यः अत्र अनियर् प्रत्ययः वर्तते। तर्हि अत्र वे इत्यत्र यकारस्य
हलन्तमित्यनेन संज्ञां जातायां वे अनीयर इत्यस्य वे ए अनीय शो अनीय ग्लै अनीय म्लै अनि इत्यवस्थायाम् अत्र वे इत्यत्र अव आदेशस्य अय आदेशस्य शो इत्यत्र अव आदेशस्य ग्लै इत्यत्र आय आदेशस्य एवमेव अत्र म्लै इत्यत्रापि आय आदेशस्य प्राप्तिर्भवति। अत्र एतान् सर्वान् प्रबाध्य अत्र आत्वं भवति। तेन अत्र आत्वे सति वा अनीय इत्यवस्थायाम् अत्र सवर्णदीर्घे सति वानीयं शानीयम् एवमेव ग्लानीयं म्लानीयम् एतानि रूपाणि निष्पद्यन्ते। यद्यपि यत्र परत्वात् अय अव आय एतेषाम् आदेशानां प्राप्तिर्वर्तते, किन्तु अन्तरङ्गं कार्यं किं वर्तते? आत्मम्। अन्तरङ्गं कथं वर्तते? यतोहि यत्र यत् आत्मं वर्तते तत् केवलं षित् भिन्नं प्रत्ययं वाञ्छति, केवलम् एजन्तं षित् भिन्नं प्रत्ययं वाञ्छति। किन्तु यह आय आदेशः अव आदेशः अय आदेशः अव आदेशः एते यत् वर्तन्ते ते तत्र किं वाञ्छन्ति? ते ए ओ ऐ औ एतेषां स्वरूपं तु वाञ्छन्ते एव, अनन्तरम् अचि परेऽपि वाञ्छन्ति। अचि परे एतस्य सत्त्वात् अत्र अचि इत्यस्य अधिकस्य तत्र स्थितेः सत्त्वात् अत्र अन्तरङ्गः भवति, अत्र अन्तरङ्गं भवति, अत्र आत्वम्। अतः अत्र भगवान् भाष्यकारः एव कथयति अत्र आत्वं च प्राप्नोति एते च विधयः, अर्थात् अय अव आव एते विधयः प्राप्नुवन्ति, परत्वात् एते विधयः स्युः। तत्र अन्तरङ्गतः आत्वं भवति, अत्र आत्वं क्रियते। एवमेव तत्र ग्लायति इति ग्लैः, म्लायति इति म्लैः। अत्रापि किं वर्तते चेत् अत्र ह्रस्वः स्यात् तर्हि तु अत्र ह्रस्वस्य छेच इति सूत्रेण अत्र तुगागमस्य अत्र यदा ग्लायति इति ग्ला म्लायति इति म्ला इति क्युबन्तं भवति, क्युब् प्रत्ययम् आदाय अत्र आत्वं क्रियते, तर्हि ग्लाच्छत्रं म्लाच्छत्रम् इति भवति। तेन अत्र तुगागमं तत्र अथवा अत्र एवम् अपि करणीयं, तत्र ग्ला इति म्ला इति छत्रम् अत्र आत्ममपि प्राप्नोति, अनन्तरम् अत्र नपुंसकम् आदाय ह्रस्वत्वमपि प्राप्नोति, द्वयोः प्राप्तिर्भवति। यतोहि ग्ला इति ग्ला अत्र चेत् तस्य विशेषणं स्यात् तर्हि नपुंसकह्रस्वस्य प्राप्तिः भवितुम् अर्हति। तेन छेतुक इति तुगागमे सति ग्लिच्छत्रं म्लिच्छत्रम् इत्यादि रूपं वा स्यात्, अथवा अत्र आत्मं प्राप्नोति, अत्रापि अत्र ग्लैच्छत्रं म्लैच्छत्रम् इत्यत्र अत्र किं भवति? अत्र छे च दीर्घं च इति सूत्रं वर्तते। यत् सूत्रम् अत्र कथयति तस्य तात्पर्यं किमस्ति तत् वदामि तावत्। सूत्रमस्ति यः तुगागमं यत् सूत्रं तुगागमं विदधाति तस्य किं स्वरूपं वर्तते कथयामि तावत्। तत्र एवं सूत्रमस्ति दीर्घात् छे परे तुक् स्यात्। अत्र ग्लै इति म्लै इति यत् दीर्घः वर्तते, अतः दीर्घात् सूत्रेण अत्र तुगागमस्य प्राप्तिर्भवति, आत्मस्यात् प्राप्तिर्भवति। अत्र आत्मं भवति अन्तरङ्गतः आत्मे कृते सति, यद्यपि तत्रापि तुगस्य प्राप्ति भवितुम् अर्हति,
किन्तु अत्र पदान्तत्वमादाय विकल्पेन प्रवृत्तिर्भवति दीर्घायतनेन नित्यप्रवृत्तिः स्यात् इति तत्र स्वरूपं वर्तते इति धिया तत्र एतत् उदाहरणम् उक्तं भगवता भाष्यकारेण। यतो हि अत्र उच्यते ग्लाच्छत्रम् इति विषये अत्र प्रदीपकारः विभज्यान्माख्याने ग्लै आनीय इति स्थिते अनिमित्तकत्वात् आत्मं भवति अन्तरङ्गतः। ग्लाच्छत्रम् इति विषये कथयति ग्ला म्ला इति कुद्वन्तं पदम्। अत्रापि तथा विभज्यान्माख्याने ग्लै छत्रम् इति स्थिते यदि पूर्वं तुक् स्यात् दीर्घाति सूत्रेण तुक् स्यात् तर्हि ऐजन्तत्वाभावात् तत्र आत्मं न स्यात् यथा तत्र ढौकितेति इत्यत्र। एवं उपदेशग्रहणानपेक्षया चैतत् उदाहरणं तत्र वर्तते। एवम् अत्र वर्तते। नागेशभट्टः एतस्य विषये व्याख्यानं विदधाति। वस्तुतः अत्र क्युबन्तं यत् अत्र कर्तरि क्युप्रत्ययः वर्तते। यतो क्युप्रत्ययः द्विविधः वर्तते। एक तत्र भावे भवति स्त्रियाम् इत्यस्य परिषत् इत्यस्य यत् रूपं तादृशं भवति। एवं तत्र एकं च क्युप् च सूत्रे कर्तरि भवति। अत्र कर्तरि क्युप् प्रत्ययः। अत एव कर्तरि क्युबन्तेन षष्ठी समासः। यथा पूर्वम् अस्माभिः उक्तं ग्लायति इति ग्ला ग्लः क्षत्रम् इति ग्ला क्षत्रम् यथा विश्वपा इति रूपं चलति तथैव ग्ला इति रूपं प्रचलति अत्र। एवं अत्र विचारः। अत्र नपुंसकोपसर्जन ह्रस्वत्वं च प्रयोजनम् एतत् सूत्रस्य वर्तते। कथम्? अतिर्यत्र अतिन्वत्र अतिरिच्छत्रम् अतिनुच्छत्रम् आराशस्त्रीदम् धानाशस्कुलीदम् निष्कौशाम्बीदम् निर्वाराणसीदम् निष्कौशाम्बिच्छत्रम् निर्वाराणसिच्छत्रम् एतानि प्रयोजनानि सन्ति। पूर्वम् एतेषाम् उदाहरणानां स्वरूपं कीदृशं वर्तते, कीदृशम् एतेषां तत्र सिद्धि प्रकारस्य तत्र उत्पादनं भवति इतावत् पूर्वं ज्ञातव्यं वर्तते। अत्र अतिर्यत्र अतिन्वत्र अतिरिच्छत्रम् अतिनुच्छत्रम् इतावत् विचारयामः। रायम् अतिक्रान्तः इति अतिरै इति सूत्रं वर्तते, तत्र स्वरूपं भवति। अनन्तरम् अत्र इति शब्दः वर्तते। एवं नावम् अतिक्रान्तः अतिनौ अतिनौ इति भवति, अतिरै इति भवति। यतोहि रायम् अतिक्रान्तः यत् कुलं तत् अतिरीकुलं भवति। अत्र ह्रस्वः भवति। ह्रस्वः नपुंसकत्वात् अत्र ह्रस्वः भवति। अतएव नपुंसक ह्रस्वः। अस्य ह्रस्व विषये अत्र स्वरूपद्वयम् उक्तं वर्तते। अत्र नपुंसक ह्रस्वः अथ च उपसर्जन ह्रस्वः। अत्र कथं भवति एतत् स्वरूपं तावत् ह्रस्वो नपुंसके प्रातिपदिकस्य इति सूत्रेण भवति नपुंसक ह्रस्वः। गोस्त्रीरुपसर्जनस्य इति सूत्रेण भवति उपसर्जन ह्रस्वः। अतः ह्रस्व विधायकं सूत्रम् अन्यत् अन्यत् वर्तते। तत्र रायम् अतिक्रान्तः क्रान्तं यत् कुलं तत् अतिरीकुलं भवति। एवं नावम् अतिक्रान्तः यत् कुलं तत् अतिनुकुलं भवति या अतिनौ इति रूपं भवति। तत्र ह्रस्वे सति अतिनुकुलम् इति भवति। अत्र किमस्ति? एवमेव अतिरैच्छत्रम् इत्यत्रापि अत्र रायम् अतिक्रान्तं यत् छत्रं तत् अतिरैच्छत्रम् इति स्वरूपं भवति। तत्र समासाधिकारी ह्रस्वाधिकारी सति अतिरिच्छत्रम् इति भवति। एवं नावम् अतिक्रान्तं यत् छत्रं तत्
नौ छत्रम इत्यवस्थायां ह्रस्वादिकार्ये सति अतिनु छत्रम इति भवति। एवमेव तत्र आराशस्त्रीदम् आराशस्त्रीदम् अत्र आराशस्त्री इदम् इति स्वरूपं वर्तते। अत्र किं भवति? आराशस्त्री छत्रम् आराशस्त्री छत्रम् इत्यत्र धानाशस्कुली इति एवं वर्तते। अत्रापि किं भवति? अत्र आराशस्त्री यस्मिन् कुले तत्कुलम् आराशस्त्री कुलम् इति भवति। एवं धानाः शस्कुल्याः यस्मिन् कुले तत् धानाशस्कुली कुलं भवति। अत्र कुलम् इति विशेष्यम् आदाय अत्र आराशस्त्री इदं कुलम् धानाशस्कुली इदं कुलम् एतत् स्वरूपं स्वीकरोतु। अत्र किं भवति? अत्र आराशस्त्री इदं धानाशस्कुली इदम् इति अत्र स्वरूपं वर्तते। अत्र गोस्त्रीविसर्जन इत्यनेन ह्रस्वस्य प्राप्तिर्भवति अथ च सवर्णदीर्घस्य प्राप्तिर्भवति। किं भवतु अत्र इति तावद् विचारः। एवमेव कौशाम्ब्याः निष्क्रान्तम् इदं कुलं वाराणस्याः निष्क्रान्तम् इदं कुलं निष्कौशाम्बी इदं कुलं निर्वाराणसी इदं कुलम् एवं कौशाम्ब्याः निष्क्रान्तं छत्रं वाराणस्याः निष्क्रान्तं छत्रम् अत्रापि तत्र उपसर्जनस्य प्राप्तिः तुगस्य च प्राप्तिर्भवति। एवं बहुतानि उदाहरणानि सन्ति। पुनः शृण्वन्तु। रायम् अतिक्रान्तः यत् कुलम् अत्र अति रि कुलम् एवं अति नौ कुलम् ह्रस्वादिकार्ये सति अति रि कुलम् अति नु कुलम् इति भवति। एवमेव तत्र अत्र इति शब्दः युज्यते तर्हि अति रि अत्र अति नु अत्र विशेषत्वेन छत्र इति शब्दः क्रियते तर्हि अति रि छत्रम् अति नु छत्रम् इति भवति। आराशस्त्री यस्मिन् कुले तत् आराशस्त्री इदं कुलम् एवं धानाशस्कुली यस्मिन् कुले तत् धानाशस्कुली इदं कुलं कौशाम्ब्याः निष्क्रान्तः इदं कुलम् इति निष्कौशाम्बी इदं कुलं वाराणस्याः निष्क्रान्तः इदं कुलम् इति निर्वाराणसी इदं कुलं निष्कौशाम्ब्याः निष्क्रान्तः इदं छत्रम् इति निष्कौशाम्बी छत्रम् वाराणस्याः निष्क्रान्तः यत् छत्रम् तत् निर्वाराणसी छत्रम् एवं उदाहरणानि सन्ति। पुनः अस्माभिः पठितानि सन्ति। अधुना अत्र कार्यं किं भवति? किञ्च भवितव्यं, कस्य च प्राप्तिः कस्य च विधानं भवति तावत् उच्यते। अत्र अति रि अत्र अति नु अत्र इति स्वरूपं वर्तते। वस्तुतः स्वरूपं किं भवति? अति रै अत्र अति नौ अत्र यणः अपि प्राप्तिर्वर्तते। नहीं, तत्र आय आदेशस्य आव आदेशस्य प्राप्ति वर्तते। नपुंसक ह्रस्वस्य च प्राप्तिर्वर्तते। किं भवेत् अत्र? तो परत्वात् अत्र अय आदेशस्य अव आदेशस्य ह्रस्वस्य च प्राप्तिर्वर्तते। किन्तु अत्र किं भवति? अत्र परत्वात् अत्र एते विधयः अर्थात अत्र आय आदेशः आव आदेशः स्यात्, किन्तु
परत्वं प्रबाध्य नपुंसक ह्रस्वस्य अंतरंगत्वात् तत् नपुंसक ह्रस्वः भवति। तेन अतिरि अत्र अतिनु अत्र इति जायते। अनन्तरं यणि सति अतिर्यत्र अतिर् अतिन्वत्र इति रूपं जायते। एवमेव अतिरै छत्रम् अतिनौ छत्रम् अत्र। अत्रापि किं भवति? अत्रापि ह्रस्वस्य प्राप्तिर्भवति। एवं अत्र तुगागमस्य प्राप्तिर्भवति। अत्र तुगागम प्रबाद्य अत्र तुगागम भवति दीर्घात् सूत्रेण तुगागमस्य प्राप्तिर्भवति। तं प्रबाध्यते नपुंसक ह्रस्व अत्रापि तत्र नपुंसक ह्रस्वः भवति। तेन अतिरि छत्रम् अतिनु छत्रम् अनन्तरं तुगागमे सति अतिरिच् छत्रम् अतिनुच् छत्रम् इति रूपं निष्पद्यते। एवमेव तत्र आराशस्त्री इत्यत्र अत्र आरा इति शब्देन शस्त्री इत्यनेन शब्दः आरा इति शब्दः वर्तते शस्त्रविशेषः। सः तत् आरा इति शस्त्रत्वेन इति यः शस्त्रं धारयति सः आराशस्त्री इति। आरा इति शस्त्रं धारयति इति आराशस्त्री भवति। अत्र आराशस्त्री तत्र आरा इति आरा इति शस्त्री वर्तते यस्मिन् कुले तादृशं कुलम् आराशस्त्री कुलम् इति भवति। आराशस्त्री इदम् अत्र उत्सर्जन ह्रस्वस्य प्राप्तिः। अथ च अत्र प्राप्तिर्भवति सवर्णदीर्घस्य प्राप्तिर्भवति। अत्र सवर्णदीर्घश्चेत् स्यात् तर अरः शस्त्रीदम् इति स्वरूपं न भवेत् इति कृत्वा तत्र दीर्घात् पूर्वम् अस्माद्धेतु ह्रस्वः भवति अनन्तरं दीर्घः इति एतस्य स्वरूपं वर्तते। एवमेव धानाशुष्कुल इत्यत्रापि बोध्यम्। कौसम्ब्या निष्क्रान्तः इदं कुलम् एवं रीत्या अत्र निष्कौशाम्बी इदं निर्वाराणसी इदं भवति। अत्रापि ह्रस्वस्य प्राप्तिः अथ च सवर्णदीर्घस्य प्राप्तिः। अत्र अन्तरङ्गतः अत्र उत्सर्जन ह्रस्वः भवति। अनन्तरम् अत्र एकादेशः भवति। तेन निष्कौशाम्बीदं निर्वारणसीदम् इति रूपं तत्र निष्पद्यते। एवं निष्कौशाम्बी छत्रम् इत्यत्र निर्वाणसी छत्रम् इत्यत्रापि उत्सर्जन ह्रस्वस्य प्राप्तिः तुगागमस्य प्राप्तिः। पूर्वम् अत्र ह्रस्वः भवति अनन्तरम् अत्र ह्रस्व तत्र छेच इति सूत्रेण तुगागमे कृते सति निष्कौशाम्बी छत्रं निर्वाणसी क्षत्रं स्यात्। पूर्वं तुगागमः स्यात् तर्हि ह्रस्वः न स्यात् इति दोषः। तो एवं अत्र नपुंसकोत्सर्जन ह्रस्वत्वं च प्राप्नोति। अत्र नपुंसकं च उपसर्जनं च इति नपुंसकोपसर्जनौ तयोः ह्रस्वत्वम् इति नपुंसकोपसर्जनत्वम्। अतएव अत्र द्वन्द्वान्ते श्रूयमाणं पदं प्रत्येकमेव सम्बन्धित रीत्या नपुंसक ह्रस्वत्वम् उपसर्जन ह्रस्वत्वं च एवं रूपेण तत्र विचारः कर्तुं शक्यते। अन्यथा नपुंसकोपसर्जन ह्रस्वत्वं च इत्युक्ते तत्र ज्ञानं न भवितुमर्हेत्। यतोहि नपुंसक ह्रस्वः अन्यः अथ च उपसर्जन ह्रस्वः अन्यः। सूत्रमपि तत्र भिन्नं भिन्नं वर्तते। ह्रस्वो नपुंसके प्रातिपदिकस्य इति नपुंसक ह्रस्व विधायकं सूत्रं वर्तते। अथ च गोस्तिरूपसर्जनस्य इति च सूत्रम् उपसर्जन ह्रस्वस्य विधायकं वर्तते इति सूत्रस्य भिन्नत्वात् तत्र कार्यमपि भिन्नं भवति। अतएव अत्र उदाहरणविषये तत्र द्विविधम् उदाहरणम् अत्र दत्तं वर्तते इति ज्ञातव्यं वर्तते। अन्यत् तत्र विचारः भवति तु यणेकादेश गुणवृद्ध्यौ त्वदीर्घे त्वमुमे त्वरि विधिभ्यः। अत्र अनेकेषां तत्र प्रयोगः वर्तते। तुक् यण् एकादेशः गुण वृद्धि औत् दीर्घ इत् मुम एत् रि एते विधयः सन्ति। एतेषां तानि तानि उदाहरणानि सन्ति। यणेकादेश गुण वृद्ध्यौ त्वदीर्घे त्वमुमे त्वरि विधिभ्यः तुक् भवति अन्तरङ्गतः। उदाहरणानि पश्यन्तु तावत्। यणादेशस्य विषये अग्निचिदत्र सोमसुदत्र। अग्निं चिनोति सोमं सुनोति इति विग्रहः। अत्र क्युप् प्रत्ययः भवति। क्युप् च इति सूत्रं वर्तते। कर्मण्यण् इत्यस्य अधिकारे वर्तते। कर्म उत्पदे धातोः क्युप् प्रत्ययः भवति। यथा
अग्निं चिनोति सोम सुनोति इति विग्रहे अत्र क्युप् चेति क्युप् कृते सर्वापहारलोपे ह्रस्वस्य पिति कुत्तुके तुगागमे सति अग्निचित् सोमसुत् इति प्रयोगो सिद्ध्यः। अत्र अग्निची अत्र ची चने इति धातुः अत्र शुञ् अभिषवे इति धातुः भवति। अग्निची अत्र सोमसु अत्र इत्यवस्थायाम् अत्र तुगागमस्य प्राप्तिः वर्तते। युकोयणि सूत्रेण यणः प्राप्तिः भवति। किं भवेत् अत्र परत्वात् अत्र यणादेशस्य प्राप्तिर्भवति, किन्तु अन्तरङ्गात् अत्र तुगागमः भवति। तेन अग्निचिदत्र सोमसुदत्र इति सिद्ध्यति। एवमेव अग्निचित् इदं सोमसुत् उदकम् प्रयोगः स एव वर्तते, उदाहरणस्वरूपं भिन्नं वर्तते। अत्र तुगागमात् प्राक् अग्निचि इदं सोमसु उदकम् इति वर्तते। तो अग्निचि इदम् इत्यत्र आकाशवर्णे दीर्घ इत्यनेन दीर्घस्य प्राप्ति एवं सोमसु उदकम् इत्यत्रापि आकाशवर्णे दीर्घस्य सूत्रेण दीर्घरूपस्य एकादेशस्य प्राप्तिर्भवति। अथ च ह्रस्वस्य पितृकृत्तुक सूत्रेण अत्र तुगागमस्य प्राप्तिर्भवति। परत्वात् अत्र सवर्ण दीर्घस्य प्राप्तिः अत्र अन्तरङ्गत्वात् भवति। तेन अग्निचिदं सोमसुदुदकम् इति रूपं निष्पद्यते। एवमेव अग्निचिते सोमसुते अत्रापि तादृशमेव स्वरूपम्। अग्निचित्यवस्थायाम् अत्र तस्मात् यदा ङे इति प्रत्ययः क्रियते तो अग्निचि ङे इति भवति। ङकारस्य संज्ञायां जातायां लोपे च कृते अग्निचि ए सोमसु ए इत्यवस्थायाम् अत्र भी संज्ञायां जातायां घेरङ् इति सूत्रेण गुणस्य प्राप्तिर्वर्तते। ह्रस्वस्य पितृकृत्तुक सूत्रेण तुगागमस्य प्राप्तिर्भवति। अत्र परत्वात् गुणस्य प्रवृत्तिर्भवति। अन्तरङ्गत्वात् तं प्रबाध्य अत्र अन्तरङ्गकार्यं भवति तुगागमः। तेन अग्निचिते सोमसुते इति रूपं भवतः रूपे भवतः। एवमेव तत्र वृद्धिविषये अपि चिन्तनमस्ति। प्ररिच्छकः प्राच्छकः अत्र एवमस्ति। प्ररिच्छकः इत्यवस्थायां रिच्छति इति रिच्छकः रिच्छधातोः अत्र डबल् प्रत्ययः तेन रिच्छकः इति रूपं निष्पद्यते। प्रकृष्टः रिच्छकः इति प्राच्छकः रिच्छकः इति भवति। अत्र किमस्ति प्ररिच्छकः इत्यवस्थायाम् अत्र वृद्धेः प्राप्तिर्भवति। सूत्रं वर्तते उपसर्गादृति धातुः इति सूत्रेण अत्र तस्य प्राप्तिरस्ति। एवं च अत्र प्ररिच्छकः इत्यवस्थायाम् अत्र वृद्धेः प्राप्तिः भवति। एवमेव अत्र ह्रस्वस्य पितृकृत तुक् इत्यनेन तुगागमस्य प्राप्तिर्भवति। न अत्र छेच इति सूत्रेण तुगागमस्यापि प्राप्तिः भवति। न तो एवं नास्ति कथयामि तावत्। अत्र प्ररिच्छकः अत्र वृद्धेः प्राप्तिर्भवति। प्ररिच्छकः इति प्राच्छकः। अथ च अत्र गुणस्य प्राप्तिर्भवति। गुणस्य प्राप्तिरस्ति। एवं तत्र वृद्धेरपि प्राप्तिर्भवति। गुणं प्रबाध्य अत्र वृद्धिर्भवति इति स्वरूपं वर्तते प्ररिच्छकः प्राच्छकः। एवं औत्वात् अग्निचिति सोमसुति अत्र एवं स्वरूपं वर्तते। अत्र किमस्ति अग्निं चिनोति तादृशमेव स्वरूपं यथा पूर्वमुक्तमासीत्। अग्निचि इति सोमसु इति प्रातिपदिक संज्ञायां जातायाम् अत्र ङि प्रत्ययः अग्निचि ङि सोमसु ङि इति भवति। अत्र घि संज्ञायां जातायाम् अच्छघे इति सूत्रेण अत्र
किं भवति अत्र ङि इत्यस्य औत्वं भवति अथ च तस्य अत्वं भवति। तेन यथा हरौ इति रूपं निष्पद्यते तथैव अग्निचौ सोमसौ इति रूपं स्यात्, किन्तु औत्वं प्रबाद्य औत्वम् अत्वं च प्रबाद्य अत्र भवति तुगागमः, तेन अग्निचित् इति भवति सोमसुति भवति। एवमेव जगद्भ्याम् इति वर्तते। जगद्भ्यां जनगदभ्यां, जगद्भ्यां गच्छति इति जगत् इति भवन्तः जानन्ति एव। एवं जनं गच्छति इति जनगः, जनं गच्छति जनगत् इति भवति। कथं तत्र गच्छति इति जगत् इत्यत्रापि क्युप् प्रत्ययः, क्युपः अत्र सर्वद्भावात् अत्र द्वितीये कृते सति जग इति रूपं निष्पद्यते। क्युप् च इत्यनेन तत्र क्युप् प्रत्ययः भवति। न क्युप् प्रत्ययः तु तत्र विधायकं तत्र सूत्रं भिन्नं वर्तते। अथ च अत्र ह्रस्वस्य तुगागमस्य प्राप्तिर्भवति। अथ च भ्याम् इत्यवस्थायाम् अत्र सुपिच इति सूत्रेण दीर्घस्य प्राप्तिर्भवति। जग भ्याम् तुकः प्राप्तिः, भ्याम् परे अत्र सुपिच इति सूत्रेण दीर्घस्य प्राप्तिः अत्र भवति। अत्र दीर्घं प्रबाद्य अत्र तुगागमः भवति ह्रस्वस्य सूत्रेण, तेन जगत् भ्याम् अत्र तकारस्य जस्ते अधिकारी कृते सति जगद्भ्याम् विरुद्धेन। एवमेव जनगद्भ्याम् इत्यत्रापि बोध्यम् तादृशमेव स्वरूपं वर्तते। ईत्वात् अत्र जगत्यति जनगत्यति अत्र एतादृशं स्वरूपं वर्तते। अत्र किमस्ति स्वरूपम् एतस्य, किंच तात्पर्यम् अत्र उच्यते। जगत्यति इत्यत्र जनगत्यति इत्यत्र आत्मानं एवं तो आत्मानं अत्र जगत् इच्छति जनगत् इच्छति इति स्वरूपं वर्तते। अत्र किं करोतु, क्यच् प्रत्ययं करोतु, यदा पुत्रीयते इत्यत्र भवति। अत्र यतो यद्यपि एतादृश स्वरूपं भवति नहि, जगत् इति स्वरूपं निष्पन्नं भवति, तस्मात् तत्र क्यच् प्रत्ययः। तत् चेत् विभज्यान्माख्यानं क्रियते, यथा अस्माभिः पूर्वमुक्तम् आसीत्। यदा तत्र विभज्यान्माख्यानं नाम वाक्यसंस्कारपक्षे तत्र प्रत्येकं तत्र तस्मिन्नेव समये भवति इति मत्वा एतादृशं स्वरूपं तदुक्तं वर्तते। तत्र जग इति स्वरूपं वर्तते, क्यच प्रत्ययः, तस्मात् तत्र तिप् प्रत्ययः तत्र धातु संज्ञायां जातायां लट्लकारे कृते सति जग जग यति इति रूपं वर्तते। अत्र क्रचिच सूत्रेण इत्वस्य प्राप्तिः ह्रस्वस्य एवं छेच् तत्र ह्रस्वस्य पितुः इति सूत्रेण तुगः प्राप्तिः वर्तते। किं भवति अत्र इत् परत्वात् इत्वस्य प्राप्तिः, अन्तरङ्गत्वात् तत्र इत्वं तत्र तुगागमः भवति, तेन जगत् यति इति भवति, जनगत्यति इति भवति। एवम् एतादृशं स्वरूपम् एतस्य वर्तते। एवमेव अत्र जगत्यति एवं मुमः इत्यस्य अग्नि चिन्मन्यः सोमसुन्मन्यः अत्र आत्मानम् अत्र अग्निचित् मन्यते, आत्मानं सोमसुत् मन्यते। अत्र आत्मानं अग्निचिं मन्यते, अग्नि सोमसुं मन्यते, अग्निचिन् मन्यते, अग्निसुं मन्यते इति स्वरूपं वर्तते। अत्र खच् भवति, मुमागमस्य प्राप्तिर्भवति अत्र, अथ च तत्र तुगागमस्य प्राप्तिर्भवति। तो मुमागमं प्रबाद्य अद्रुजसन्तस्य मुक् सूत्रेण अत्र मुमागमस्य प्राप्तिर्भवति, तुगागमस्य प्राप्तिर्वर्तते। परत्वात् मुमागमस्य प्राप्तिः तं प्रबाद्य अत्र
तुगागमः भवति तेन अग्निचिन्मन्य इति भवति तकारस्य अत्र अनुनासिके सति अग्निचिन्मन्यः सोमसन्मन्यः इति भवति एत्त्वविषये एवं तादृशं स्वरूपं जगद्भ्यः जनगद्भ्यः अत्रापि गच्छति इति जगत् जनं गच्छेति जनगत् तादृशमेव स्वरूपं वर्तते अत्र विभाज्यान्माख्याने जग तत्र भ्यस् विभक्ति जग भ्यस् जनग भ्यस् अत्र तुगागमस्य प्राप्तिर्वर्तते बहुवचने झल्येत् इति सूत्रेण एत्वस्य प्राप्तिर्वर्तते परत्वात् एत्वस्य प्राप्तिः तं प्रवाद्य अन्तरङ्गत्वात् अत्र तुगागमः भवति तेन जगद्भ्यः एवं तत्र जनगद्भ्यः इति रूपं निष्पद्यते एवं तादृशं स्वरूपं वर्तते एवं सुकृत्यति पापकृत्यति अत्रापि तादृशं स्वरूपं वर्तते अत्र किमस्ति अत्रापि सुष्ठु करोति पापं करोति इति विग्रहे अत्र क्युत् प्रत्ययः भवति तेन सुष्ठुकृत् सुकृत पापकृत इति भवति अत्रापि सुकृत इति शब्दात् पापकृत इति शब्दात् अत्र किं भवति अत्रापि यदा अत्र एतस्मिन् स्थले यदा यङ् प्रत्ययः क्रियते तर्हि यङ् नहीं तत्र क्यच् प्रत्ययः क्रियते सुक्रीकृत य पापकृत य इत्यवस्थायाम् अत्र रिङ् इति सूत्र रिङ् ऋता इति सूत्रार्थः रिङ् इत्यस्य प्राप्तिर्भवति अथ च यतो यत्र ऋकारान्तः धातुः वर्तते क्रि इति अतः अत्र रिङ् इत्यस्य प्राप्तिर्भवति अथ तुगागमस्य प्राप्तिर्भवति परत्वात् तत्र रिङ्गागमस्य प्राप्तिः तं प्रवाद्य अत्र तुगागमः भवति तेन सुकृत्यति पापकृत्यति इति रूपं तत्र भवतः उनयोः रूपं स्वरूपं भवति एवमेव अत्र लिखितं तुक्ष प्राप्नोति इति विधेयश्च प्राप्नुवन्ति परत्वात् एते विधेयाः स्युः किन्तु तुक् भवति अन्तरङ्गतः एवम् एतानि स्वरूपाणि अत्र दर्शितानि भगवता भाष्यकारेण एतस्य सूत्रस्य प्रयोजनं यतो हि एते विधयः ये प्राप्नुवन्ति अत्र ते सर्वे परत्वादेव भवन्ति चेत् एतत् सूत्रं न स्यात् तर्हि परत्व इति व्यवस्था कथं भवेत् अत्र अन्तरङ्गतः अत्र एतानि कार्याणि ये भवन्ति तत्र परकार्यं प्रभाते तादृशः विचारः एव न भवितुमर्हति अतः एतत् सूत्रस्य प्रयोजनं वर्तते एवं रूपेण सम्यक् व्याख्यानम् अत्र कृतं वर्तते अत्र पुनः विचारः भवति अनगानङ्भ्यां च इति वार्तिकं प्रयोजनविषयः वर्तते अनगानङ्भ्यां चेति वक्तव्यं सुकृत् आनङ् सुकृत् दुष्कृतौ अत्र किमस्ति अत्र सुष्ठु करोति इति सुकृत् एवं तत्र दुःखेन करोति दुष्कृत् इति भवति अत्र उभयत्र यथा पूर्वमुक्तमासीत् प्रत्ययः ह्रस्वस्पृक्तेन तुगागमे सति सुकृति शब्दात् दुष्कृति शब्दः निष्पद्यते अत्रापि विभज्यान्याख्याने इति विषये एव चर्चा वर्तते यतो हि यानि उदाहरणानि यत्र दत्तानि सन्ति तानि विभज्यान्याख्याने अर्थात् तत्र वाक्यसंस्कारपक्षम् आदाय तत् यथा कथञ्चित् एतेषां व्याख्यानं भवितुमर्हति इति तात्पर्यं पश्यन्तु तावत् तत्र किमस्ति अत्र सुक्रि इति शब्दः भवतु किप् प्रत्ययः वर्तते तुगागमः साम्प्रतं नास्ति तुगागमात् प्रागेव प्रातिपदिक संज्ञा जाता अनन्तरम् एकत्वविवक्षां सु इति भक्तिः भवति सुक्रि सु इति जायते उकारस्य संज्ञां जाता सुक्रि स इति भवति अत्र किमस्ति अत्र तुगागमस्य प्राप्तिः वर्तते ऋदु सनस्पुरदंसोने हसां च इति सूत्रेण अनङ् इत्यस्य प्राप्तिर्वर्तते अत्र किं स्यात् परत्वात् तत्र अनगादेशस्य प्राप्तिर्भवति तं प्रवाद्य अत्र एतस्मिन् स्थले अत्र किं भवति अत्र भवति तत्र
तुक् प्रत्यय ह्रस्वस्मृति तुगागम सवति तेन सुकृत सा इति जायते हलङ्ग्यादि लोपे सकार से कृते से सुकृति शब्द निष्पद्यते इति एतस्य स्वरूप। एवं सुकृति शब्द दुष्कृति शब्द तो सुकृच्च दुष्कृच्च इति सुकृत दुष्कृतौ इति एवं रूपेण इतरेतर द्वंद्व समासः प्रवर्तते। यथा माता च पिता च इति माता पितरौ इति भवति। तो अत्र सुक्री दुष्क्री औ इति स्वरूपं वर्तते। अत्र एकं सूत्रं वर्तते आनङ् ऋतो द्वन्द्वे। आनङ् ऋतो द्वन्द्वे इति सूत्रेण अत्र सुकृत यक्री घटकः ऋकारः तस्य आनङ् इति आदेशस्य प्राप्तिः वर्तते। तुगागमस्य उभयत्र च प्राप्तिर्वर्तते। फलदात्र परत्वात् आनगादेशस्य प्राप्तिः तम अंतरंगतः तुगागमे सति सुकृत दुष्कृतौ इति रूपं निष्पद्यते। अन्यथा सुका दुष्कृतौ इति रूपं स्यात्। तो अत्र तुक् प्राप्नोति सुकृत इत्यत्र अनगादेशस्य प्राप्तिरासीत्। सूत्र दृश्यते सुक्री इत्यवस्थायां तत्र आनङ् आदेशस्य प्राप्तिर्भवति। परत्वात् अत्र आनङ् अनयोः प्राप्तिः वर्तते किन्तु उभयोः प्रबाद्य अत्र तुगागमः भवति। तेन सुकृत इति रूपं सुकृत दुष्कृतौ इति रूपं सिद्ध्यतः इति विचारः अत्र सञ्जातः। अत्र कश्चन विचारः वर्तते। कः विचारः केन कृत्वा वर्तते? सुकृत दुष्कृतौ इति विषये अत्र प्रदीपकारः किञ्चित् वक्ति। कथं पुनरत्र आनङ् प्राप्नोति यावता विद्यायोनि सम्बन्धवाचिनां हृदन्तानां द्वन्द्वे सविहिता इत्यर्थः। अर्थात सुकृत दुष्कृतौ इत्यत्र आनङ् इत्यस्य प्राप्तिर्भवति। यतोहि विद्यायोनि सम्बन्धे इति विशेष तत्र सत्त्वात् तत्रैव आनङ् ऋतो द्वन्द्वे इति सूत्रेण आनङ् इत्यस्य प्राप्तिर्भवति। अत्र सुकृत शब्दः दुष्कृत शब्दः न च विद्या संबंधी वाची वर्तते न च योनि संबंधी वाची वर्तते। यथा माता पितरौ इत्यत्र योनि संबंधी वाचिनौ एतौ शब्दौ भवतः तत्र प्राप्ति तथा भवितुम् अर्हति। अत्र कथं स्यात् इति प्रश्नः। किन्तु यत् उदाहरणं भाष्यकारेण अत्र दत्तं वर्तते तत् मन्ये एतत् उदाहरणं तत्र उचितं नास्ति। एतस्य विषये तत्र किञ्चित् अन्यत् उदाहरणं तत्र दत्तं भवेत्। एतत् उदाहरणं चिन्तनीयं वर्तते इति अत्र कथनमस्ति। तत्र प्रदीपकारस्य अर्थात् प्रदीपकारः भाष्यविषये किञ्चित् स्वकीयं मतं प्रस्तौति। चिन्तमेतत् इति विषये नागेशभट्टः किञ्चित् भिन्नतया प्रस्तौति। सः कथयति सुकृतादि शब्दयोः प्रकरणादिना यदा ऋत्विक् विशेषे पर्यवसानं तदा इदम् उदाहरणं भवितुम् अर्हति। तात्पर्यं किमस्ति? यतोहि ऋत्विक् शब्दः यः वर्तते तस्य सम्बन्धः विद्यासम्बन्धी भवति। यतोहि ऋत्विक् कः भवति? ऋतौ यजते इति ऋत्विक्। यः तत्र यागकर्मणि तत्र कार्यविधानाय नियुक्तः भवति। यः कश्चन एकस्य वेदस्य वेत्ता भवति सः तत्र यागकर्मणि तत्र ऋत्विक्पदेन स्थाप्यते। तत्र वेदाध्यायी श्रृङ्गवेदाध्यायी तत्रापि उच्यते। ब्राह्मणः कश्चन तस्मिन् विषये तत्र विद्यासम्बन्धत्वात् तत्र अध्ययनं विना कथं ऋत्विक्त्वं तत्र आगच्छेत् इति कृत्वा तत्र विद्यासम्बन्धः वर्तते। तस्मिन् प्रसंगे चेत् तत्र सुकृत दुष्कृत शब्दः भवेत् तत्र एतौ शब्दौ भवेतां तदा तत्र सति द्वन्द्वे एतादृशी स्थितिः भवितुम् अर्हति इति कृत्वा सुकृत दुष्कृत दुष्कृतौ यत् सुकृत दुष्कृतौ इति यत् उदाहरणं भगवता भाष्यकारेण दत्तं वर्तते तत् समीचीनमस्ति। एतत् उच्यते। तात्पर्यं किमस्ति तस्य विषये? अत्र चेत् बलाबल विचारः क्रियेत तर्हि किम् तस्मिन् विषये कथनीयं भवेत्? अत्र एवं वर्तते यत् सामान्यतया यदा सुकृत दुष्कृतौ इति शब्दः स्यात् समस्तः तदा एतस्य
उदाहरणत्वेन एतस्य दानं अनुचितं वर्तते। तद्रीत्या कैयटस्य कथनम् उचितम् अस्ति। किन्तु यदा तत्र ऋक्तिसम्बन्धिविषये यथा उच्यते तदा विद्यासम्बन्धस्य तत्र सत्त्वात् अयं प्रयोगः भवितुमर्हति इति रीत्या अत्र समाधानं दत्तं वर्तते नागेशस्य। यद्यपि ऋत्युक् अपि परम्परया तस्य विद्यासम्बन्धत्वं भवति, विद्यासम्बन्धेन इत्युक्ते गुरुशिष्ययोः यत्र तात्पर्यं भवति, ऋत्युक् तत्र यत् कर्म अर्हति तत्र साक्षात् तत्र शिष्यस्य स्थितिर्नास्ति, न च गुरोर्स्थितिरस्ति। यदा अध्यापनं विदधाति, अध्यापनकार्यं वा करोति, अध्ययनं वा करोति, तस्मिन् विषये तथा वक्तुं शक्यते। तथापि अध्ययनं विना वेदाद्यध्ययनं विना ऋत्युक्कर्म कर्तुं नार्हति इति कृत्वा परम्परया तत्र तादृशः विद्यासम्बन्धः वर्तते इति कृत्वा तदुदाहरणं भवितुमर्हति इति वक्तुं शक्यते। अस्तु तावत्। अन्यत् उदाहरणं तत्र प्रयोजनत्वेन तत्र वार्तिकम् अत्र दत्तं वर्तते। यङादेशे गुणात् इति। अत्र किमस्ति? अत्र यङादेशो भवति अन्तरङ्गतः प्रयोजनं धीयति रियति यङादेशः प्राप्नोति गुणश्च परत्वात् गुणः यङादेशो भवति अन्तरङ्गतः। अत्र धीधारणे एवं तत्र धीधारणे इति धातु ऋगतौ इति धातुः वर्तते, अथवा तत्र मन्ये कस्मिंश्चित् अन्य अर्थे वर्तते रि धातुः, साम्प्रतं तत्र स्मरामि। तत्र धी इति धातुः रि इति धातुः। अयं तत्र धी इति धातुः रि इति धातुः उभौ अपि एतौ धातु तत्र तुदादि गणस्य वर्तेते। तत्र धी इति धातोः रि इति धातोः लटि तिपि सति धी ति रि ति इति भवति। तुदादिभ्यः श इति सूत्रेण श प्रत्यये कृते सति धी आति रि आति इति अवस्था भवति। अत्र इगो सूत्रेण अत्र यणः प्राप्तिर्वर्तते, एवं तत्र इयङादेशस्य प्राप्तिः वर्तते। अत्र किं भवेत्? इङादेशो वा स्यात् अथवा अत्र गुणो वा स्यात्। गुणः अपि प्राप्तिर्भवति, यतोहि अत्र गुणस्यापि प्राप्तिर्वर्तते। किं स्यात्? अत्र परत्वात् गुणस्य प्राप्तिर्भवति, किन्तु अन्तरङ्गात् अत्र इयङादेशो भवति। तेन अत्र धीयति रियति इति रूपं निष्पद्यते। अत्रापि एतस्य उदाहरणतः तदैव सिद्ध्यति यथा अत्र विभज्यान्वाख्यानः क्रियते। यतोहि श इति स्यात् अत्र, यतो गुणस्य प्राप्तिः अत्र ति इति तत्र प्रत्ययमादाय भवितुमर्हति। श इति प्रत्ययमादाय न भवितुमर्हति। कथं? तत्र किञ्चित् गुणनिषेधः स्यात्। यतोहि सार्वधातुकसंज्ञायां तत्र श इत्यस्य जातायां तत्र सूत्रं वर्तते सार्वधातुकमपि अपि सार्वधातुकं ङित्वात् भावात् किञ्चित् गुणनिषेधः स्यात्। गुणस्य प्राप्तिरेव नास्ति। अतः गुणकथनस्य तत्र कथनं तत्र असङ्गतं प्रतीयते। तत्र श इति प्रत्ययमादाय, अतः अत्र गुणस्य प्राप्तिर्वर्तते। तर्हि ति इति प्रत्ययमादाय, किन्तु ति इति प्रत्ययमादाय गुणस्य प्राप्तिः कथं भवितुमर्हति? मध्ये तु श इति प्रत्ययः चेत् सार्वधातुकार धातु इति सूत्रेण गुणस्य प्राप्तिः मन्यते, तर्हि न भवितुमर्हति। कथं? मध्ये षकारस्य सत्त्वात् यदि सार्वधातुकात् पूर्वत्व विशिष्ट गन्तङ्गस्य गुणः भवति तस्य सूत्रस्य अर्थः वर्तते। फलतः अत्र सार्वधातुकार धातु सूत्रेण गुणस्य प्राप्तिर्न भवितुमर्हति, अपि तु पुगन्तलघुपधस्य च इति सूत्रमादाय अत्र प्राप्तिः भवितुमर्हेत् इति कृत्वा तादृशः विचारः अत्र दत्तः वर्तते इति ज्ञातव्यं भवति। एवमेव अत्र अन्यत् प्रयोजन तत्र सूचकमत्र वार्तिकं वर्तते भगवतः कात्यायनस्य उमगादेशश्च। यथा तत्र इयङादेशे विषये विचारः, तत्रैव उमगादेशविषयेपि विचारः अत्र वर्तते। उमगादेशश्च इति वक्तव्यं प्रादुद्रुवत् प्रासुस्रुवत् इत्यत्र अस्ति। अत्र किमस्ति?
अत्र प्रादुद्रुवत् पाशुश्रुवत् इति अत्र विचारः वर्तते। अत्र एवमस्ति यत् प्रपूर्वकात् अत्र द्रु इति धातुः वर्तते। तो द्रु इति धातुः, तस्मात् लुङ्लकारः अत्र एवमेव तत्र भवति। छी प्रत्ययः अत्र चिलि इत्यस्य स्थाने अत्र चङ् भवति, अडागमः भवति। तो अद्रु आ अत् इत्यवस्थायां, यतो हि अत्र इकारस्य लोपः अति झि इत्यत्र अति इति आदेशः, अनन्तरं तत्र इकारस्य लोपः प्रादृ अ अत् इति स्थितिर्वर्तते। अत्र चङ् इति दित्ते द्रुदु द्रुदृ इति भवति। अद्रु द्रु अ अत् इति वर्तते। अत्र उमगादेशस्य प्राप्तिर्वर्तते। अथ च अत्र गुणस्यापि प्राप्तिर्वर्तते। अत्र यतो हि अकारस्य चङ् घटकस्य अत्र अर्धातुक संज्ञा वर्ते एवं अर्धासार्वधातुकार्धवति सूत्रस्य गुणस्य प्राप्तिः एवं अत्र उमगादेशस्य प्राप्तिः। परत्वात् तत्र गुणस्य प्राप्तिर्भवति, तं प्रबाध्य अन्तरङ्गत्वात् अत्र उमगादेशः भवति। तेन प्रादुद्रुवत् इति रूपं वर्तते एवं श्रु धातोः प्राशुश्रुवत् इति रूपं भवति। एवं तस्य रूपं वर्तते। अत्र टिप्पणीकारः एकः कथयति, अत्र भाष्यग्रन्थः यः उमगादेशश्च चेति वक्तव्यं प्रादुद्रुवत् प्राशुश्रुवत् इति वर्तते, किन्तु इतः अपेक्षयापि उमगादेशः प्राप्नोति गुणस्य, परत्वात् गुणः स्यात् उमङ् भवति अन्तरङ्गतः इत्यंशः भाष्यस्य त्रुटितः वर्तते। सोऽपि अंशः अत्र दातव्यः एवं रूपेण अत्र विचारः वर्तते। अग्रेपि तत्र विचारः, यतोहि समयः तादृशः नास्ति येन तस्यापि वार्तिकस्य व्याख्यानम् एतस्मिन् समये भवितुमर्हेत् इति कृत्वा अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।